ॐ नमः सिद्धेभ्यः। ॐ नमः सिद्धेभ्यः। श्री वीतरागाय नमः। ॐ नमो हर्ते भगवते श्रीमते पार्थीर्थंकराय द्वादश गण परिवेष्टाय सुगुल्यानाय पवित्राय सर्वज्ञाय स्वयंभुवे सिद्धाय भूताय परमात्मे परम परम सुखाय त्रिलोके मही व्याप्ताय अनंत संसार चक्र परिमर्दनाय अनंत दर्शनाय अनंत ज्ञानाय अनंत सुखाय अनंत वीराय त्रिलोके वशंकराय सत्य ज्ञानाय सत्य भांडे धरणेन पंडल मंडल मंडिताय ऋषि आरिका श्रावक श्राविका विमुक्त संगुपसर्ग विनाशनाय घाती करम विनाशनाय घाती करम विनाशनाय अपवायम छिन छिन विविंदे मृत्युम अतिकामम अतिकामम क्रोधम सर्वोत्सर्गम सर्वविघ्नं सर्वभयं सर्वराज्यभयं सर्वाग्निभयं सर्वशत्रुभयं सर्वचोरभयं सर्वदुष्टभयं सर्वरघुभयं सर्वचक्रं भयं सर्वपरमन्त्रं सर्वशूलरोगं सर्वक्षयरोगं सर्वकुष्ठरोगं सर्वक्रूररोगं सर्वनरमारीं सर्वगजमारीं सर्वाशमारीं सर्वगौमारीं सर्वमहिषमारीं सर्वधन्यमारीं सर्ववृक्षमारीं सर्वगुलमारीं सर्वपत्रमारीं सर्वपुष्पमारीं सर्वफलमारीं सर्वराष्ट्रमारीं सर्वदेशमारीं सर्वविश्वमारीं सर्ववेतालसाकनीभयं सर्ववेदनीयं सर्वमोहनीयं सर्वकर्माष्टकं छिन्छे। ओम सुदर्शन मम चक्रम विक्रम तेजो बल शौर्य वीर्य शांति कुरु कुरु सर्वजनानंदनम सर्वभव्यानंदनम सर्वगोकुलानंदनम सर्वग्राम नगर खेत करवट मटन पतन द्रोणम शंभानंदनम सर्वलोकानंदनम सर्वदेशानंदनम सर्वयजानंदनम सर्वदुःख हन हन दय दय पच पच कुट कुट शीघ्रम शीघ्रम यत् सुखं त्रिलोकेषु व्याधिवसन वर्जितम् अव्ययं क्षेमम् आरोग्यं स्वस्तिरस्तु विधीयते। शिवमस्तु। बोध धन धान्य सदास्तु। चंद्र प्रभु वासुपूज्य मल्ली वर्धमान पुष्पधन शीतलनाथ मुनीश्वर नैमिनाथ पार्श्वनाथ इत्येभ्यो नमः। श्री शांतिरस्तु, शिवमस्तु, जयोस्तु, नित्यमारोग्यमस्तु, सर्वेषां पुष्टिरस्तु, तुष्टिरस्तु, समृद्धिरस्तु, कल्याणमस्तु, सुखमस्तु, अभिवृद्धिरस्तु, कुलगोद धन धान्य सदास्तु। श्री सर्वं बलायु आरोग्य ऐश्वर्य अभिवृद्धिरस्तु। ओम ह्रीं हरं नमो संपूर्ण कल्याण मंगल रूप मोक्ष पुरुषार्थ च भवतु। ओम नमो हरते भगवते श्रीमते प्रक्षीणासे दोषकलमसाय दिव्य तेजो मूर्त्याय नमः। श्री शांतिनाथाय शांति कराय सर्वपाप नाशनाय सर्व विनाशनाय सब रोगोपसर्ग मृत्यु विनाशनाय सर्व क्षुद्रोपद्रव विनाशनाय सर्व क्षाम डामर विनाशनाय। ओम राम ह्रीं रूं रों अशिवशाय नमः। सर्व देशस्य चतुर्विसंगस्य तथैव सर्व विश्वस्य तथैव मम शांतिधारा कर्तानां श्रेष्ठी श्रीमान रविकांत जैन जी सह परिवार से श्रेष्ठी श्रीमान गौरव जी रजनी जी मेरू जी सह परिवार से सर्व संस्थानम अवैधानाम के कार्यकर्ता सह परिवार से मंजू सह परिवार से ज्ञानदानम गुरुकुल के छात्र छात्रा सह परिवार से सर्व शांति कुरु कुरु तुष्टिं कुरु कुरु पुष्टिं कुरु कुरु स्वाहा। शांति श्री रुद्रजनेश्वरी शासिनानां शांति निरंतर तपो भविभावितानां शांति कसाजवति भैरवानां शांति स्वभाव महिमाने पंगितानां संपूजिकानां प्रतिपालिकानां यतीन्द्रिशामानि तपोधनानां देशस्य राष्ट्रस्य पुरस्य राज्ञा करोतु शांति भगवान जिनेन्द्रं करोतु शांति भगवान जिनेन्द्रं करोतु शांति भगवान जिनेन्द्रं। बोली 1008 श्री शांतिनाथ भगवान की जय। 24 तीर्थंकर भगवान की जय। संसारी महादुख सागर में प्रभु ते खाते।